श्री सुब्रह्मण्याष्टोत्तर शतनामावलिः। ॐ स्कन्दाय नमः। ॐ गुहाय नमः। ॐ षण्मुखाय नमः। ॐ फालनेत्रसुताय नमः। ॐ प्रभवे नमः। ॐ पिङ्गळाय नमः। ॐ कृत्तिकासूनवे नमः। ॐ शिखिवाहाय नमः। ॐ द्विषड्भुजाय नमः। ॐ द्विषण्नेत्राय नमः। ॐ शक्तिधराय नमः। ॐ पिशिताशप्रभञ्जनाय नमः। ॐ तारकासुरसंहर्त्रे नमः। ॐ रक्षोबलविमर्दनाय नमः। ॐ मत्ताय नमः। ॐ प्रमत्ताय नमः। ॐ उन्मत्ताय नमः। ॐ सुरसैन्यसुरक्षकाय नमः। ॐ देवसेनापतये नमः। ॐ प्राज्ञाय नमः। ॐ कृपाळवे नमः। ॐ भक्तवत्सलाय नमः। ॐ उमासुताय नमः। ॐ शक्तिधराय नमः। ॐ कुमाराय नमः। ॐ क्रौञ्चधारणाय नमः। ॐ सेनान्ये नमः। ॐ अग्निजन्मने नमः। ॐ विशाखाय नमः। ॐ शङ्करात्मजाय नमः। ॐ शिवस्वामिने नमः। ॐ गुणस्वामिने नमः। ॐ सर्वस्वामिने नमः। ॐ सनातनाय नमः। ॐ अनन्तशक्तये नमः। ॐ अक्षोभ्याय नमः। ॐ पार्वतीप्रियनन्दनाय नमः। ॐ गङ्गासुताय नमः। ॐ शरोद्भूताय नमः। ॐ आहुताय नमः। ॐ पावकात्मजाय नमः। ॐ जृम्भाय नमः। ॐ प्रजृम्भाय नमः। ॐ उजृम्भाय नमः। ॐ कमलासनसंस्तुताय नमः। ॐ एकवर्णाय नमः। ॐ द्विवर्णाय नमः। ॐ त्रिवर्णाय नमः। ॐ सुमनोहराय नमः। ॐ चतुर्वर्णाय नमः। ॐ पञ्चवर्णाय नमः। ॐ प्रजापतये नमः। ॐ अहपतये नमः। ॐ अग्निगर्भाय नमः। ॐ शमीगर्भाय नमः। ॐ विश्वरीतसे नमः। ॐ सुरारिघ्ने नमः। ॐ हरिद्वर्णाय नमः। ॐ शुभकराय नमः। ॐ वटवे नमः। ॐ वटुवेषभृते नमः। ॐ पूष्णे नमः। ॐ गभस्तये नमः। ॐ गहनाय नमः। ॐ चन्द्रवर्णाय नमः। ॐ कलाधराय नमः। ॐ मायाधराय नमः। ॐ महामायिने नमः। ॐ कैवल्याय नमः। ॐ शङ्करात्मजाय नमः। ॐ विश्वयोनये नमः। ॐ अमेयात्मने नमः। ॐ तेजोनिधये नमः। ॐ अनामयाय नमः। ॐ परमेष्टिने नमः। ॐ परब्रह्मणे नमः। ॐ वेदगर्भाय नमः। ॐ विरट्सुताय नमः। ॐ पुलिन्दकन्याभर्ते नमः। ॐ महासारस्वतावृताय नमः। ॐ आश्रितखिलाधात्रे नमः। ॐ चोरघ्नाय नमः। ॐ रोगनाशनाय नमः। ॐ अनन्तमूर्तये नमः। ॐ आनन्दाय नमः। ॐ शिखण्डीकृतकेतनाय नमः। ॐ डम्भाय नमः। ॐ परमडम्भाय नमः। ॐ महाडम्भाय नमः। ॐ वृषाकपये नमः। ॐ कारणोपातदेहाय नमः। ॐ कारणातीतविग्रहाय नमः। ॐ अनीश्वराय नमः। ॐ अमृताय नमः। ॐ प्राणाय नमः। ॐ प्राणायामपरायणाय नमः। ॐ विरुद्धहन्त्रे नमः। ॐ वीरघ्नाय नमः। ॐ रक्तास्याय नमः। ॐ श्यामकन्धराय नमः। ॐ सुब्रह्मण्याय नमः। ॐ गुहाय नमः। ॐ प्रीताय नमः। ॐ ब्रह्मण्याय नमः। ॐ ब्राह्मणप्रियाय नमः। ॐ वेदवेद्याय नमः। ॐ अक्षयफलदाय नमः। ॐ वल्लीदेवसेनासमेत श्रीसुब्रह्मण्यस्वामिने नमः। इति श्री సుబ్రహ్మణ్యాష్టోత్తరశతనామావళిః సంపూర్ణం. నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఆఫర్ బడ్జెట్లో ఏవైనా ప్రోడక్ట్స్ కొనాలనుకునేవారు డిస్క్రిప్షన్లో ఇచ్చిన టెలిగ్రామ్ లింక్పై క్లిక్ చేయండి.